स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं कण्ठकेनैव कण्ठकम् इति पाठस्य शब्दार्थान् अभ्यासञ्च पठिष्यामः। व्याधः हंटर, शिकारी बहेलिया। स्वीयां स्वयं की, हिज ओन। दौर्भाग्यात् अनफॉर्चुनेटली। बद्धः, he was caught। पलायनम रनिंग अवे, पलायन करना, भाग जाना। नि अधिकम अवेदयत न्यवेदयत यण संधि निवेदन किया, ही कन्वेड। मोचयिष्यसि, मुक्त करोगे, छुड़ाओगे, मीन्स इफ यू फ्री मी। निरसारयत, निहि अधिकम असारयत निरसारयत, ही टुक अवे। क्लांतः, टायर्ड, थका हुआ, निका थका हुआ मीन्स वेरी मच टायर्ड। पिपासुहु, प्यासा, थर्स्टी। शमया, शांत करो, ब्रिंग इट डाउन। बुभुक्षितः, भूखा, हंग्री। भणितम, कथितम, उक्तम, कहा, टोल्ड। प्रक्षालयन्ति, धोते हैं, वॉश। विसृज्य, छोड़कर, लीव। निवर्तन्ते, कम बैक, चले जाते हैं, लौटते हैं, दे गो बैक। उपगम्य, पास जाकर, गोइंग नियर। विरमन्ति, विश्राम करते हैं, टेकिंग रेस्ट। कुठारैहि, कुल्हाड़ियों से, एक्स, द एक्स which is used to cut the trees. प्रहृत्या, hitting. छेदनम, कट, छेदनम, हट, काटना। लोमशिका, लोमड़ी, फॉक्स। नीलीना, छुपी हुई, हाइडिंग। उपसृत्या, उपगम्य, उपसृत्य, उभयत्रापि लेप् प्रत्ययः। उप अधिकं सृ अधिकं लेप्, उपसृत्य समीपं गत्वा। मातृस्वसः, है मौसी, मौसी, मातृः स्वसः, मातृस्वसः। समागतवती, समागतवती, यू केम। निखिलाम, संपूर्णाम, एवरीथिंग। बाढ़म, ठीक है, अच्छा, अवश्यम। प्रत्यक्षम, अपने समक्ष, सामने, डायरेक्टली। प्रत्यक्षम, डायरेक्टली, आई वांट टू सी हाउ यू आर कॉट इन द नेट। कण्टकेनैव कण्टकम् इति पाठः अद्य। वृत्तान्तं, पूरी कहानी, द कंप्लीट स्टोरी। प्रदर्शयितुं, प्रदर्शन करने के लिए, टू शो। प्राविशत, प्र अधिकम अविशत, प्राविशत, सवर्ण दीर्घ संधि। प्रवेश किया, इट एंटर्ड। कूर्धनम, उछल कूद, जंपिंग। अनारतम, लगातार, कंटिन्यूअसली। श्रांतः, वेरी मच टायर्ड, थका हुआ। प्रत्यवर्तत, प्रति अधिकम आ अधिकम अवर्तत, प्रत्यवर्तता, यण् संधिः अस्ति।
लौट आया, came back. एतस्य समाप्तेः अनन्तरम् अद्य वयम् अभ्यासं सम्पादयामः। कण्ठकेनैव कण्टकम् इति पाठस्य प्रथमः अभ्यासः अस्ति एकपदेन उत्तरं लिखता। किञ्चित् बृहत् करोमि वा? अस्तु, करिष्यामि। एकपदेन उत्तरं लिखताम्। व्याधस्य नाम किम् आसीत्? प्रथमः प्रश्नः। चञ्चलः व्याघ्रं कुत्र दृष्टवान्? द्वितीयः प्रश्नः। कस्मै किमपि अकार्यं न भवति? तृतीयः प्रश्नः। बदरीगुल्मनां पृष्ठे का निलीना आसीत्? इति चतुर्थः प्रश्नः। सर्वः किं समीहते? इति पञ्चमः प्रश्नः। निस्सहायो व्याधः किमयाचत? इति पञ्चमः षष्ठः प्रश्नः। एकैकस्यापि प्रश्नस्य उत्तरं पश्यामः। व्याधस्य नाम किम् आसीत्? What was the name of the hunter? What is the name of the hunter? चञ्चलः। व्याधस्य नाम चञ्चलः। किम् आसीत्? चञ्चलः। अत्रैव अस्ति उत्तरं। The answer for the first question is in second question. Many times it so happens that the questions asked in the question paper will have the answers in the question paper itself. That's why the good sign of a good student is, first you should not start soon after taking the question paper, you should not start answering. What should you do? First, from the beginning to end, you should read. CBSE gives you 15 minutes, 20 minutes time to read the question paper. First of all, reading is very important. By reading, you will understand what are all the answers you know and what you don't know. And at the same time, what you know, that you should write easily. And for many questions, the answer will be there in the paper, especially in unseen passage. When you are reading, read the paragraph 2-3 times. When you read the paragraph, those words will be registered in your mind. So then when you read the questions, automatically the answer will come. So if you have read the lesson thoroughly, soon after you see the question, you will remember the answer. Tasmat prathamam आदर्शवचनम्। अध्यापकः पठति, यदा अध्यापकः पठति सम्यक् श्रोतव्यम्। अनन्तरं स्वयं पठनीयं, खुद पढ़ना है। You should read the lesson thoroughly. Then solving the exercise will be very easy. व्याधस्य नाम किम् आसीत्? चञ्चलः। व्याधस्य नाम चञ्चलः आसीत्। व्याधः व्याघ्रं कुत्र दृष्टवान्? Where did hunter see the tiger? In jungle? No. Near the pond? Where did he see? कुत्र? उत्तरम् अस्ति? अत्र अस्ति वा? नास्ति। जाले। कुत्र दृष्टवान्? जाले। जले नास्ति, जाले। जालं मीन्स् नेट्। कुत्र दृष्टवान्? जाले दृष्टवान्। कस्मै किमपि अकार्यं न भवति? For whom nothing is bad work. Nothing is bad for whom? For you and me. What you have to do in the class, that is the good. What you are not supposed to do, you know. Karyam, akaryam. For whom nothing is bad. God? No. Kasmai kimapi akaryam na bhavati. Do you remember? What did tiger tell?
When you are hungry, nothing is bad. खलु? बुभुक्षितस्य बुभुक्षिताय चतुर्थी विभक्तिः अस्ति खलु? बुभुक्षिताय किमपि अकार्यं न भवति. One who is hungry, he can do anything to get the food. कस्मै बुभुक्षिताय इति लेखनीयम्. बदरी गुल्मनां पृष्ठे का निलीना आसीत्. Who was hiding behind the bushes. न बदरी गुल्मनां पृष्ठे. गुल्मा bush. Behind the bush who was hiding. का निलीना आसीत्. Who was hiding? का आसीत्? लोमशिखा. का आसीत्? लोमशिखा. सर्वः किं समीहते. सर्वः स्वार्थं समीहते. उत्तरं किं? सर्वः स्वार्थं समीहते. The punch dialogue of this lesson is that सर्वः स्वार्थं समीहते. Everybody becomes selfish. Everybody sees the benefits for himself. सर्वः किं समीहते. सम अधिकम ईहते. सम अधिकम ईहते. समीहते. संयोगः. I have asked in the monthly test, what is the samyoga? Many of you don't know what is samyoga. Kim samihate. Nissahayo vyadha kim ayachata. So helpless tiger. Nissahayo vyagraha kim ayachata. Vyadaha kim ayachata athava vyagraha kim ayachata. This should be vyagraha. Nissahayah vyagraha pranabhiksham ayachata. So you should not get confused between vyadha and vyagra. Who was helpless? The tiger was helpless. Nissahayah vyagraha pranabhiksham ayachata. See, whether I am telling right or not, you should not come. You should decide that whether I am telling or wrong. व्याधः निस्सहायः नासीत्. यदि पाठं पश्यामः वयं जानीमः. पश्यन्तु. व्याघ्रः निस्सहायो भूत्वा अपतत् प्राणभिक्षाम इव च अयाचता. सो इट इज व्याघ्रः. व्याधः इति नास्ति. व्याघ्रः निस्सहायः प्राणभिक्षाम किम अयाचता. द आंसर इज प्राणभिक्षाम. प्राणभिक्षाम अयाचता इति उत्तरं भवति. भवन्तः लिखन्तु यदि स्पष्टम् आवश्यकं. प्राणभिक्षाम् इव इति न लेखनीयं. केवलं प्राणभिक्षाम् इति लेखनीयं भवति. इदानीं पुनः प्रश्नानाम् उत्तराणि पश्यामः. प्रथमः अभ्यासः अस्ति. किमस्ति प्रथमः अभ्यासः? एकपदेन उत्तरं लिखता. व्याधस्य नाम किम् आसीत्? चञ्चलः. चञ्चलः व्याघ्रं कुत्र दृष्टवान्? जाले. कस्मै किमपि अकार्यं न भवति? बुभुक्षिताय. बुभुक्षिताय. बदरी गुल्मनां पृष्ठे का निलीना आसीत्? लोमशिखा. का? लोमशिखा. सर्वः किं समीहते? सर्वः स्वार्थं. स्वार्थं समीहते. निस्सहायो व्याघ्रः. एतत् अशुद्धमस्ति. व्याघ्रः
किम् अयाचत संयोगः अत्रापि किम् अधिकम् अयाचत किमयाचत व्याघ्रः किम् अयाचत प्राणभिक्षां किम् अयाचत प्राणभिक्षाम् अयाचत पुनरेकवारं वदामि स्पष्टतया लिखन्तु व्याधस्य नाम किम् आसीत् चञ्चलः चञ्चलः व्याघ्रं कुत्र दृष्टवान् जाले कस्मै किमपि अकार्यं न भवति बुभुक्षिताय बदरीगुल्मनां पृष्ठे का निलीना आसीत् लोमशिखा सर्वः किं समीहते स्वार्थं निस्सहायो व्याघ्रः किम् अयाचत प्राणभिक्षाम् अस्तु भवतु शुभदिनं भवतु अनुदिनं गृहे एव तिष्ठन्तु स्वस्थाः भवन्तु आगामिनी कक्षायाम् अनन्तराभ्यासं पठामः।